ओम ओ क्ली ग्लौ गंग गणपतए नम वरवरदर्वजनमेवशमानय स्वाह ओम ऐं ह्रीं श्रीं श्रीमात्रे नम शिवशक्ण्येन् ओं नम ओम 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 श्री गुरुभ्यो गुरभ्यो नमगलचल्लवेणुगोपालेय स्वामीन ओम ओम झम राोम तरगण नम शिवाय वेणु दत्तात्रेय नम ओं मईं तरोग ब्रूँ ओम वेण राम ओं राम राीमराँ विष्णुशक्त नम కమలాల శ్రీ మేరు చక్రమానవం శ్రీమాత్రే నమ శ్రీ గౌరీ గౌరీదేవతయౌరీశ్రోత్రీ గౌరీదశకంబ్దస్థాపితుతిల लोकातीतैर्योगिविरन्तश्चिरमृग्याम् बालादित्यश्रेणि समानद्युतिपूजा गौरीमम्बामं गुरुहाक्षे महमीडे प्रत्याघारध्यसमाधिस्थितिभाजा चित्ते निर्वृत्ति काष्ठं कलयन्ति सत्यज्ञानानन्दमयं तं तनुरूपा गौरीमम्बमम्बुरुघा क्षीमहमीडे चन्द्रपीडानन्नितवन्दस्मितवक्त्रा चन्द्रपीडालं कृतनीलालगभारा इन्द्रोपेन्द्रमिन्दोऽपि इन्द्रोपेन्द्राचितपदम्बुजयुग्मा गौरीमम् बामं मम्बुरुघाटी महमीडे आदिक्षन्तमक्षरमूर्त्या विलसन्ति भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तं तटिलाभावाम् गौरीमम्ब मम बुरुहाचे महमीडे मूलाधारादुत्थिताविद्याविधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्ज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्तं सुखरूपां गौरीमम्ब महमीडे नित्यःशुद्धो निष्कलक्नुयको जगदीशः साक्षीयस्य सर्गविधौ संहरणे च शिष्यत्रणक्रीडनलोलां शिवपत्नी गौरी बं महमीडे यस्य बुरुहा जगदण्डं भूयो भूयः प्रादुर्भूदुद्धितमेव अत्या साधंताज राध्रो विहर ती गौरीम बामं बुरोहास मोतम प्रोतमशेष मणिमाला सूत्रे यदा चरं चाप्यचरपदव्यांबा मं बुरोहा महमीडे नानाकारै शक्तिकदम्बैर्भुवन भुवनानि व्याप्तस्तै स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतां मानतु भाजां गौरीमं वामं बुरुहाखे महमीडे आश भेशविनाशं विदधानाम् ஜியன பராம் புருஷா மீ தீசாங்கௌரீமோருமீடே பிரலே பாவசுதான भक्त्या नित्यं जल्पति गौरी दशकम यहः वाचां सिद्धिम संपदमग्र्याम् शिवभक्तिं तस्य अवश्यं पर्वतपुत्रे विदधाति इति श्रीमद् परमहंस परिव्राजक आचार्यस्य त्रिगोईन्द भगवत पूज्यपाद शिष्यस्य श्रीमच्चान्कर भगवत कृतो गौरी दशकं सम्पूर्णं ॐ श्रीगौरीदेवतायै नमः ॐ श्रीगौरीदेवतायै नमः श्रीगौरीनवरत्नमालिकास्तवः

लोचनविजितकुरङ्गी मातङ्गिं नौमि शङ्करार्धाङ्गे कमलां कमलजकान्तां कमला कलसारसदत्तकान्त करकमलां कर करयुगलविद्रुतकमलां विद्रुत कमलां विमलां कमलां कोडसकलकलां सुन्दरहिमकर वन्दनां

पालित सुत जन कदंबा मृदुल भजे सहे रंबा शरणागत जन भरण वरुणा वरुणालयाब्ज चरण मणिमय दिव्या भरण चरण भोजत सेवको धरण कुंगस्थनजित कुंभा गुतपरिंभा शिवेन गुहडिंभा दारितसुम्भनिसुम्भां नक्षितरम्भां पुरो विगतधम्भां नत जनरक्ष दीक्षां दक्षां प्रत्यक्ष दैवता वाहीकृतहर्यक्षां क्षपिता विपक्षां सुरेश कृतरक्षां धन्यां सुरवरं मान्यां हिमगिरिकन्यां त्रिलोकमोर्धन्याम्

श्रीगौरीनवरत्नमालिकास्तवः सम्पूर्णं ॐ श्रीगौरी सप्तश्लोकी श्रीगौरीसप्तश्लोकीस्तुतिः करोपान्ते कान्ते वितरणरवन्ते विदधति नवां वीणा भिरुचिभरेणाङ्कवदनां सदा वन्दे मन्देतरमतिरहं देरहं देशिकवशात् कृपालम्बा अम्बां कुसुमितकदम्बां कणगृहां शशिप्रख्यं मोक्षां कृतकमलसज्ञां तव मुखं सुधा वासंघा संस्मृतरुचिभिरासन्नमुकुमुदम् कृपात्रे नेत्रे दुरीतकोत्रे चमता सदा लोके लोकेश्वरी न मनसा अभी व्यावाधादति सबाधा हृदय मनौपम्या मनोपम्या मानौपम्याम्यारवगम्यावक निजामध्यं विद्यां नियक्त मनवद्यां नगलये नमा तंगे अंगी कृत सरस संगीत रसिकाम् पुरद्रूपाणि पावनि निरुह समीप आश्रय परागु गाधार राधा राधाधार अधरा रुचिला रा रुचि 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 ुचिध करुतिप्रीता गीता मुनि मुनिपरुपनीता तव कलात्री मावको मा कोटि कोटि मत सुकोटिकोटि गिरण बरिटी दिन कक्षाया माया शशि नलभव पदम सेव भाव्ये तव भागे विलसी जगन्माता प्रातः कमल मुखिनाथ परतर कमत्लालितुखीलाजकसाराधारा कच विजिताधर ऋचि रमेन्द्र वणी वाणी लस दशित वेणीशुभपा महक्षीमां श्यामा वामां भजमते गजारण्ये पुण्ये श्रुतजन शरण्ये भगवती जपावन्नावन्ना अनाद्यन्ता अनाद्यन्तान्ता बुधन सुसन्तानलतिका जगन्माता पूता तु जाता विजयते गौर्या सप्तस्तुतिं नित्यं प्रभाते नियतः पठेत् कस्य सर्वाणि सिध्यन्ते वाञ्छितानि न संशयः इति गौरी सप्तज्रोति स्तुतिसम्पूर्णं श्रीमङ्गलगौरीस्तोत्रमज्जरिष्ये नमः देवी त्वदीयचरणाम्बुजरेणुगौरी बालस्थलीं वहति यः प्रणतिप्रवीणः जन्मान्तरेऽपि रजनीकरचारुरेखा तां गौरयत्य चितरां किल तस्य पुंसः श्रीमङ्गले सकलमङ्गलजन्मभूमे श्रीमङ्गले सकलकल्मठतूलवग्ने श्रीमङ्गले सकलदानवदर्पहन्त्रे श्रीमङ्गले किलमिदं परिपाहि विश्वं विश्वे चरित्वमसि विश्वजनस्य कर्त्री त्वं पालयित्यसि तथा प्रलयेऽपि घन्त्रि तन्नाम कीर्तनसमुल्लसदक्षपुण्यान् होतस्विनीहरतिपातकुलवृक्षान् मातद्भवानि भवति भवती, भवती, भवती

नृतशुद्धबुद्धि निर्वाणरक्षणविचक्षणपात्रभूतान् मातस्तवाङ्ग्रियुगलं विमलं हृदिस्थं यस्यासि तस्य भुवनं सकलं करस्तं यो नाम ते जयेति मङ्गलगौरिनित्यं सिद्ध्यस्तकं न परिमुचं परिमुञ्चति तस्य गेहम्

सावित्री सित्वमसि चत्रिणि सारु लक्ष्मी कास्यां मंगल गौदि माता सुते इति ताम मरहरार्द शरीरशोभा रीमंगलाष्टक महास्तवनी नभानु देवीं

ఈ గౌరీ స్తోత్రిని ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే రోజు వింటూ ఉన్నట్టయితే ఐరారోగ్య ఆరోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది సర్వకార్య సిద్ధి కలుగుతుంది వారి సదనాన లేదు అనేది ఉండదు అంత అంతగా అంత మహిమలు వెలిగినటువంటిది ఈ యొక్క గౌరీ స్తోత్రం ఈ రోజు మంగళవారం మంగళగౌరీ గౌరీొక్క శ్రావణ మంగళవారం రోజు అయినటువంటిది లోకా సమస్తా సుఖినో భవంతు లోకా సమస్తా సుఖినో భవంతు లోకా సమస్తా సుఖినో భవంతు ఓం శాంతి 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 స్వస్త